नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर महाराजी। पश्चिमबंगाल राज्ये तृणमूल कांग्रेस दलस्य अस्य अध्यक्षायाः श्रीमती ममता बानर्जी महोदयायाः च पुनः समस्याः आवदन्ति। चत्वारः राज्यसभा सामाजिकः अपि राज्यसभा अध्यक्षं प्रति त्यागपत्राणि अदुः। विधानसभा निर्वाचनात् परं भूतपूर्व सामाजिकानां नेतॄणां सामान्यजनानां च स्थानत्यागाः सञ्जाताः भवन्ति। दलस्य 80 विधानसभा सामाजिकेषु भूरिपक्ष सामाजिकाः दल अध्यक्षां ममतां विरुद्ध्य वयमेव यथार्थ तृणमूल दलम् इति प्रख्याप्य दले प्रतिसन्धिं कुर्वन्ति। वस्तुतः तेषाम् असन्तुष्टिम् अध्यक्षां ममता बानर्जी महोदयां प्रति न, अपि तु अस्याः भागिनेयम् अभिषेक बानर्जी महोदयं विरुद्ध्य एव इति राष्ट्रीयनिरीक्षकाः अभिप्रयन्ति। भूतपूर्व भारतवित्तालयकुलपतिः श्री रघुराम राजन् महोदयः, भारतीय वंशजः अमेरिका वित्तविदग्धः श्री राज शेट्टी महोदयः, माइक्रोसॉफ्ट उप अध्यक्षा श्रीमती आशा शर्मा प्रभृतीन् वित्तविदग्धान् अमेरिका सर्वकारः तेषां फेडरल रिसर्व वित्तालये उन्नतपदविषु समस्थापयत्। बहुवर्षपर्यन्तम् अमेरिका राष्ट्रे सञ्जाता वित्तसम्मर्दं परिहर्तुं नूतन धननयरूपीकरणार्थं च तेषां नियमनानि इति ज्ञायन्ते। US वित्तालयसङ्घस्य $9 ट्रिलियन् मूल्यवतः शिष्टपत्र आलोकनमेव येषां दौत्यानि इति US फेडरल रिसर्व अध्यक्षः श्री केविन् वाश महोदयः अभिप्रैति स्म। धन्यवादः।